सीताया शुभ निमित्तानि सुंदरकांडम् तथागतं तं व्यथितामनिन्दितं व्यपेतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रिया जुष्टमिवोपजीविनः तस्याशुभं वाममराळपक्ष्म राजीवृतं कृष्णविशालशुक्लम् प्रास्पन्ददैत्यं नयनं सुखेश्या मीनाहतं पद्ममिवाभिताम्रम् भुजश्च चार्वञ्चितपीनवृत्तः पराध्यकालागरुचन्दनार्हः अनुत्तमेनाद्युषितप्रियेण चिरेण वामः समवेपतासु गजेन्द्रहस्तप्रतिमश्च पीनः तयोर्द्वयोः संहतयोः सुजातः प्रास्पन्द्यमानः पुनरूरुरस्य रामं पुरस्तात् स्थितमाचचक्षे शुभं पुनर्हेम समानवर्णम् ईषद्रजोद्वस्तमिवामलाक्ष्य वासस्थिताया शिखराग्रगत्या किञ्चित् परिश्रंशत चारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रूः सम्बोधिता प्राघपि साधुसिद्धैः वातातपक्लान्तमिव प्रनष्टं वर्षेण बीजं प्रति सञ्जहर्ष तस्याः पुनर्बिम्बफलादरोष्टं स्वक्षिभ्रुकेशान्तमराळपक्ष्म वक्त्रं बभासेसित शुक्लदंष्ट्रं राहोर्मुखाश्चन्द्रैव प्रमुक्तः सावीतशोकाव्यपनीततन्त्री शान्तज्वरा हर्षविवृद्धसत्त्वा अशोभतार्या वदनेन शुक्ले सीतां सुनारात्रिरिवोदितेन Beautiful. Super.